ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత విశ్వరూప సందర్శన యోగం 51వ శ్లోకము. अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः. అర్జునుడు పలికెను, ఓ శ్రీకృష్ణ, నీ యొక్క సౌమ్యమైన మనుష్య రూపమును చూసి నా ప్రశాంతతను మళ్ళీ పొందాను మరియు నా మనస్సు సహజ స్థితికి వచ్చినది. अर्जुन उवाच अर्जुन उवाच दृष्ट्वेदं दृष्ट्वेदं मानुषं मानुषं रूपं रूपं दृष्ट्वेदं मानुषं रूपं दृष्ट्वेदं मानुषं रूपं तव तव सौम्यं सौम्यं जनार्दन जनार्दन तव सौम्यं जनार्दन तव सौम्यं जनार्दन दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि इदानीमस्मि संवृत्तः संवृत्तः इदानीमस्मि संवृत्तः इदानीमस्मि संवृत्तः सचेताः सचेताः प्रकृतिं प्रकृतिं गतः गतः सचेताः प्रकृतिं गतः सचेताः प्रकृतिं गतः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः. अर्जुन उवाच अर्जुन उवाच दृष्ट्वेदं दृष्ट्वेदं मानुषं मानुषं रूपं रूपं दृष्ट्वेदं मानुषं रूपं दृष्ट्वेदं मानुषं रूपं तव तव सौम्यं सौम्यं जनार्दन जनार्दन तव सौम्यं जनार्दन तव सौम्यं जनार्दन दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि इदानीमस्मि संवृत्तः संवृत्तः इदानीमस्मि संवृत्तः इदानीमस्मि संवृत्तः सचेताः सचेताः प्रकृतिं प्रकृतिं गतः गतः सचेताः प्रकृतिं गतः सचेताः प्रकृतिं गतः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः. अर्जुन उवाच अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः सचेताः प्रकृतिं गतः. अर्जुन उवाच अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः सचेताः प्रकृतिं गतः. अर्जुन उवाच। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। सर्वं श्रीकृष्णार्पणमस्तु।